अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। वामे यस्य स्थिता राधा श्रीश्च यस्यास्ति वक्षसि वृन्दावनविहारन्तं श्रीकृष्णं प्रतिचिन्तये। शरमणीयदर्शनं मन्दहासरुचिराननाम्बुजं धर्मनन्दनमहं विचिन्तये। दशोपनिषत्सु अन्यतमा उपनिषत् माण्डूक्योपनिषत्। एषा उपनिषत् अथर्ववेदीय उपनिषत्। अतः अथर्ववेदीयः एव शान्तिपाठः प्रसिद्धः। यश्च शान्तिपाठः यजुर्वेदेपि, विशेषतः कृष्णयजुर्वेदे एवञ्च शुक्लयजुर्वेदेपि प्रसिद्धः। तत्र तु सस्वरः उपलभ्यमानः अपि अस्ति। समानोऽयं मन्त्रः शान्तिमन्त्रः। स च शान्तिमन्त्रः तस्य अर्थानुसन्धानं तु प्रायः असकृत् सर्वैः अपि कृतमपि। कर्णेभिः भद्रं शृणुयाम। भद्रं नाम मङ्गलं, मङ्गलं शृणुयाम। कर्णेभिः इति छान्दसः प्रयोगः। कर्णैः इत्यर्थः। कर्णैः मङ्गलस्यैव श्रवणं भवति। मङ्गलस्यैव श्रवणं सततं भवति चेदेव चिन्तनं, कथनं, व्यवहारः सर्वोऽपि समङ्गलः भवति। अतः मङ्गलवातावरणे एव निवसितुमपि अभिलषन्ति ज्येष्ठाः। यत्र ब्रह्मज्ञानिनः ब्राह्मणाः परमपुरुष उपासकाः तत्रैव परितः मम वासो भवतु इत्यपि प्रार्थनां कुर्वन्ति। तदपि परमसौभाग्यादेव केषाञ्चित् कृते लभ्यते। दिव्यदेशनिवासः, दिव्यदेशे धाम्नि परमपुरुषस्य परितः निवासः, सतां ब्रह्मवादिनाञ्च परितः उपस्थितिः, सत्सङ्गादिकं, कथाप्रवचनादिकम्, आराधनादिकं, विविधं परमपुरुषस्य उत्सवादिकं, तत्तादृशैः सहैव निवासः इति चेत् स च भाग्यवशादेव भवति। तत्तु भाग्यायत्तम्। अतः प्रार्थनामेव कुर्वन्ति उपनिषदः पाठस्य अध्ययनस्य आरम्भे। कर्णेभिः भद्रं शृणुयाम। हे देवाः, भद्रं यथा शृणुयाम तथा अस्मत्कृते भवन्तः अनुगृह्णन्तु। देवाः प्रकाशभूयिष्ठाः, प्रकाशमानाः, अस्मदपेक्षया सर्वथा
ज्येष्ठाः अतः देवानां सविधेऽपि एषा एव प्रार्थना। ये परम् इन्द्रादयो देवाः तेषां सन्निधावपि इदमेव प्रार्थनारूपं सभक्तिश्रद्धं विज्ञप्त्यादिकं समुप अर्पयन्ति। सम्यक् समीपं गत्वा परमपुरुषस्य सन्निधौ अर्पयन्ति। भद्रं पश्येम अक्षभिः। हे यजत्राः, यजदेवपूजायां यजनं यागः यजनात् त्रायन्ते इति यजत्राः। वयं यदा यागादिकं कुर्मः, आराधनादिकं कुर्मः, होमादिकं कुर्मः, अनुष्ठानादिकं कुर्मः, तेन तृप्ताः ते त्रायन्ते। तृप्ताः ते देवाः त्रायन्ते, रक्षणं कुर्वन्ति, रक्षिष्यन्ति। अतः तत्र हे यजत्राः वयं भद्रं पश्येम तथा अक्षभिः। अक्षभिः इत्यपि व्याकरणसिद्धः प्रयोगः न भवति। अतः अक्षभिः इत्यपि छान्दसप्रयोगः। इन्द्रियैः इत्यर्थः। चक्षुः इत्युक्तं चक्षुः प्रधानं च निखिलम् इन्द्रियम्। अतः इन्द्रियैः अपि वयं भद्रं शृणुयाम तथा अनुगृह्णन्तु इत्येवं रूपेण प्रार्थनां करोति। अक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसः तनूभिः देवहितं यदायुः। तत्र भगवतः स्तुत्यर्थम् अनुसन्धानार्थम् अस्मत्कृते अस्मदीयम् इन्द्रियादिकम् अत्यन्तं योग्यं भवेत्, स्थिरं भवेत्, प्रबलं भवेत्, अनुसन्धानयोग्यमेव भवेत्। मया परमपुरुषस्य स्तुत्यादिकं कर्तव्यं, मत्कृते मुखारविन्दमेव सम्यक् नास्ति, वक्तुमेव न पारयामि, स्तोत्रं कर्तुमेव न शक्नोमि, दर्शनं कर्तव्यं, चक्षुरिन्द्रियमेव सम्यक् नास्ति, श्रोतव्यं, श्रोत्रेन्द्रियं कार्यमेव न करोति। अतः इदमपि भाग्यायत्तं परमपुरुषस्य अनुग्रहेणैव प्राप्यमानं भवति। प्राप्तं चेदपि वयम् अन्यत्रैव उपयोगं कुर्मः। भगवत् स्तुति कीर्तनादिषु आस्माकीनम् इन्द्रियादिकं वयं न नियोजयामः इत्यादि स्थितिः इदानीं। कदा एतद् भवितुमर्हति? भगवत्सविधे एव यदा वयं प्रार्थयामहे तदानीमेव परमपुरुषः अनुगृह्णाति चेत् आस्माकीनं निखिलम् इन्द्रियादिकं परमपुरुषविषयकं भवति, अन्यथा तन्न भवति। कदाचित्तु अस्माकं दौर्भाग्यं वयं तादृशपरिसरे अपि स्थातुं न शक्नुमः, न इच्छामः। इच्छा नास्ति तदानीमपि वर्तामहे, एवमपि भवति। अतः भाग्यवशादेव परमपुरुषः एतद् अनुगृह्णाति। कृपया अस्मत्कृते तत्तादृशम् इन्द्रियम् अनुगृह्णातु यैश्च इन्द्रियैः तत्र भगवतः भवतः परमपुरुषस्य स्तुति कीर्तनम् आघ्राणादिकं स्तवनादिकं दर्शनादिकं सततं कुर्वन्तः भवामः। स्थिरैरङ्गैः तुष्टुवाम, भवन्तं तोषयामः, तथा अस्मत्कृते इंद्रियादिषु सामर्थ्यादिकम् अनुगृह्णातु। इसलिए बड़े बड़े संतों बोलते हैं हमें इतना शक्ति दो, इतना शक्ति दो जिससे हम आपका सेवा सतत कर पाए।
कभी भी आसक्ति ही नहीं हो, ऐसा सामर्थ्य दे दीजिए कि सतत आपका जप तप स्तुति कीर्तन सेवा चिंतन कथा श्रवण यही करते रहे। जिह्वे कीर्तय केशवं मुररिपुं चेतो भज श्रीधरं पाणिध्वंद्वसमर्चयाच्युत कथाः, ऐसा प्रार्थना करते। ये जीभ है स्तुति के लिए हो जाए, ध्यान है भगवान का चरणारविंद में रहने वाला तुलसी का सुगंध लेना जैसा हो जाए। करद्वयं सर्वदा भवतः प्रणामं कर्तुमेव उपयुक्तं भवेत्। चरणद्वयं सर्वथा भवदीयं मन्दिरमेव गन्तुं योग्यं भवेत्। श्रोत्रन्तु अच्युत कथा आलापादिष्वेव सर्वदा निरतं भवेत्, तथा मत्कृते अनुगृह्णातु तावतालं इत्येवं रूपेण प्रार्थनां करोति एकः दिव्यसूरिवर्यः। एवं स्थिरैरङ्गैः तुष्टुवाम तनूभिः यदायुः देवहितं व्यशेम। तनुः इदं शरीरं, तनूभिः नाम शरीरैः देवहितमेव व्यशेम। देवस्य कृते यत् हितं तदेव कुर्वन्तः सेवां कुर्वन्तः भवेम। तदपि कियत्पर्यन्तं? यदायुः, यावत्पर्यन्तम् अस्मत्कृते आयुः वर्तते, भवता एव अनुगृहीतं, भवता एव देवेन परमपुरुषेण अनुगृहीतम् आयुः आयुष्यं, यावदायुष्यं तवैव सेवा कर्तव्या, तथा अस्मत्कृते अनुग्रहं करोतु। निरन्तरं त्वत्सेवायामेव अहं एतेन पाञ्चभौतिकेन देहेन सर्वथा स्थिरो भवेयं, तथा अनुग्रहं करोतु। यतोहि तदेव अग्रेपि प्राप्तव्यम्, अतः तदेव मत्कृते सततं यच्छतु। सद्यस्तु वयं सर्वेपि एतद्विरुद्धमेव प्रार्थयन्तः स्मः, परन्तु उपनिषद् अस्मत्कृते तादृशमेव अनुगृह्णाति। वस्तुस्थित्या तु अस्माभिः तदेव प्रार्थनीयम् इत्यपि अस्मत्कृते शिक्षयति। स्वस्ति न इंद्रो वृद्धश्रवाः, ये इंद्रादयः ये वर्तन्ते वृद्धाः देवाः, सर्वत्र प्रसिद्धाः श्रूयमाणाः, वृद्धरूपेण ज्येष्ठरूपेण श्रूयमाणाः वृद्धश्रवाः। ज्येष्ठाः इत्येवं रूपेण ये परं श्रूयन्ते लोके, तद्रूपेण विद्यमानाः एते इंद्रादयः देवाः वृद्धश्रवाः इंद्रः अस्ति। अत एव खलु सः देवाधिदेवः। सः नः स्वस्ति करोतु, मङ्गलं करोतु, मङ्गलमेव अनुगृह्णातु इत्यर्थः। देवानाम् अनुग्रहं विना वयं मङ्गलं चिन्तयितुमपि न शक्नुमः, यतोहि भगवान् एव अवोचत्। किमिति? ये ते देवाः वर्तन्ते, देवान् भावयतानेन ते देवा भावयन्तु हः, परस्परं भावयन्तः श्रेयः परमवाप्स्यतः। देवतानां स्तुत्यादिकं भवन्तः कुर्वन्ति चेत् ते देवाः प्रत्यक्षम् आयान्ति, भवत्कृते यदपेक्षितं कर्मानुगुणं सुखसम्पत्त्यादिकं तत्सर्वम् अनुगृह्णन्ति, तत्सर्वं भुञ्जन्तः स्वीकुर्वन्तः, कर्मानुगुणं भुञ्जन्तः, तदीय आराधनादिकं कुर्वन्तः, ते भवतामनुग्रहं कुर्वन्तः, सततम् एतादृशस्तुत्यादिष्वेव भगवद् आराधनादिष्वेव
तत्र भवन्तः भवन्तु तेरेव भावयन्तु वः परस्परं भावयन्तः उभावपि श्रेयोस्थानमेव प्राप्नुतः परं श्रेयः अवाप्नुतः इत्येवं रूपेण अनुग्रहं सः स्वतः श्रीमद्भगवद्गीतायाम् अकरोत्। तद्वत् अत्र इन्द्रादयः अस्मत्कृते स्वस्ति मङ्गलमेव कामयन्ते। अतः हे वृद्धश्रवाः इन्द्रः यो वर्तते सः नः स्वस्ति करोतु। पूषा विश्ववेदाः नः स्वस्ति करोतु। पूषा सूर्यस्य 12 आदित्याः तन्मध्ये पूषन्नपि पूषन्नित्येवं रूपेण योऽयं प्रसिद्धः सः विश्ववेदाः विश्वमेव वेत्ति सः प्रत्यक्षदैवतं खलु तत् सूर्यरूपेण विद्यमानः। सः सूर्यः स्वकिरणैः सर्वत्रापि व्याप्तः अंडकोटिब्रह्माण्डमपि पूर्णरूपेण व्याप्तः सर्वत्रापि व्याप्तः स्वकिरणैः। अतः किरणैः व्याप्य सर्वं वेत्ति। अतः विश्वं वेत्ति इति विश्ववेदाः। विश्ववेदाः सः पूषा नः स्वस्ति करोतु मङ्गलं करोतु। सः सर्वं जानाति। अतः अस्मत्कृते यदपेक्षितं तत् वेदयन् ज्ञापयन् अस्मत्कृते सुष्ठु गतिं मार्गं दर्शयेत्। अत्र भास्करः सूर्यः पूषा सवितृदेवः तत्कृते अनुसंधानार्थं गायत्री मंत्रः तस्य उपासना तन्मन्त्रेण सवितृनारायणरूपेण विद्यमानस्य सूर्यनारायणस्य उपासनेन धीः बुद्धिः पूर्णरूपेण विस्तृता भवति प्रकृष्टा भवति उत्कृष्टा भवति। भगवतः रहस्यरूपेण विद्यमानं तदीयं स्वरूपमपि अवगन्तुं योग्यं भवति। भास्करस्य तस्य अनुसन्धानम्। अतः तस्य अनुसन्धानं गायत्र्यादि पुरश्चरणेन कुर्वन्तः तस्मात् विश्ववेत्तुः परस्तात् मंगलस्य कामनां कुर्वन्तु। अतः मंगलकामनां तस्य सूर्यस्य भास्करस्य परस्तात् प्रार्थयते। एतदपि अस्मत्कृते अतिवेगेन अपेक्षितं। यतोहि वयं 100 वर्षपर्यन्तमेव भवामः। तदपि देव मानं यद्वर्तते तदाधारेण न मनुष्यमानं यद्वर्तते तदाधारेण। देवः तु अस्मदपेक्षयापि अधिकं कालं भवति। अस्माकं दृष्ट्या तु वयं तु केवलं 100 वर्षम् अधिकादधिकं तदपि। अतः यद् अनुग्रहादिकं वर्तते तत्सर्वमपि अस्मत्कृते शीघ्रम् अपेक्षितं। शीघ्रं कस्मात् आयाति इति चेत् यः शीघ्रगामी देवः आगत्य अस्मत्कृते अनुग्रहं करोति तदानीमेव अस्मत्कृते तत् प्राप्तं भवति। तदानीमेव वयमपि साधनसम्पत्त्यादिकं शीघ्रं कर्तुं शक्नुमः। समयः अधिकः नास्ति। अधिकमिव भाति परन्तु नास्ति। 100 वर्षाः अधिकादधिकं तदाभ्यन्तरे अस्माभिः साधनसम्पत्त्यादिकम् अवाप्तव्यं क्षेमादिकम् अवाप्तव्यं भगवतः साक्षात्कारः अपि अवाप्तव्यः। तदीयनित्यसेवायामपि अस्माभिः प्राप्तव्यं। तत्तादृशं महत्कार्यम् अस्माकं स्कन्धे वर्तते। अतः अस्मत्कृते निखिलं परमवेगेन प्राप्तं भवेत्। यथा भगवतः सेवकेष्वेव अत्यन्तम् उत्कृष्टः अन्यतमः तार्क्ष्यः गरुडः यथा अत्यन्तं वेगेन सम्पतन् स्वकीयं
भगवत् संबंधित निखिलं कार्यं साधयति तथा अस्मत्कृते अनुग्रहाः भवेत्। तत्तादृशाः एव अस्मत्कृते आदर्शरूपेण भवेयुः। अतः योऽयं भवदीयः भृत्यः सार्वकालिकः गरुडः वैनतेयः वर्तते, देवताविशेषरूपेण पक्षिराट् रूपेण विराजमानः, सः पक्षिराट् कः? वैनतेयः गरुडः। सः वेदज्ञः इत्येवं रूपेण इव प्रसिद्धः, वेदवित् सः, स एव सम्पूर्णं रहस्यं जानाति। अत एव भगवत्सेवायां निरन्तरं विद्यमानः सः। तम् आरुह्यैव समेषां सर्वेषां कृते अनुग्रहार्थमपि सः तत्र दुष्टशिक्षार्थं शिष्टरक्षणार्थमपि प्राप्तो भवति। गजेन्द्रमोक्षादिकम् अस्मत्कृते आदर्शरूपेण उदाहरणरूपेण विद्यमानम्। एवं रूपेण परमपुरुषः अस्मत्कृते अनुग्रहं करोति, अस्माभिरपि तत्तादृशरूपेणैव भाव्यम्। अतः सः तार्क्ष्यः अस्मत्कृते स्वस्ति करोतु, मङ्गलं करोतु। स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः। यतोहि वेदस्य अध्ययनं, वेदान्तस्य अध्ययनं, वेदराशिः तस्य पुरोहितरूपेण विद्यमानः तु भगवता देवतानां सः बृहस्पतिः। सः बृहस्पतिः अपि अस्मत्कृते वेदाचार्यरूपेण विद्यमानः सः अस्मत्कृते स्वस्ति दधातु, स्वस्तेः मङ्गलस्य अनुग्रहं करोतु। तदानीमेव वयम् एतेषां परस्तात् सन्मार्गदर्शनादिकम् अवाप्य वेदरहस्यादिकं श्रुतौ भाष्यादिषु अन्यत्र सर्वत्रापि उपदिष्टम् अधिगन्तुं शक्नुमः। अथ आदौ मङ्गलं विधाय प्रार्थनाञ्च कृत्वा तां प्रार्थनाञ्च भगवति समर्प्य ओम शान्तिः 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 इति आध्यात्मिक आदिभौतिक आदिदैविकरूपञ्च शान्तिं कामयमानः प्रार्थनां करोति। भद्रं कर्णेभिः इत्यारभ्य बृहस्पतिः स्वस्ति नः दधातु इत्येतावत्पर्यन्तेन। भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ओम शांति शांति शान्तिः। सः अस्मत्कृते कल्याणं विदधातु इति प्रार्थनां कृत्वा आदिमहामन्त्रः माण्डूक्योपनिषदः हरिः ओम्। ओमित्येतदक्षरमिदं सर्वं तस्योऽव्याख्यानं भूतं भवद्भविष्यदिति सर्वमोङ्कार एव। यच्चान्यत्रिकालातीतं तदप्योङ्कार एव। आदौ अस्याम् उपनिषदि योऽयं परमात्मा अस्मत्कृते अनुग्रहं करोति, भद्रादिकमेव श्रोतुं द्रष्टुं च अनुग्रहं करोति,
देवानां परस्तादपि अस्मत्कृते मङ्गलस्य वितरणं करोति, तत्तादृशः अयं परमपुरुषः परमात्मा प्रणववाच्यः। वेदः वेदराशिः वेदराशौ च पूर्णरूपेण परमपुरुषस्यैव प्रतिपादनं तदीयं स्वरूपमेव उपपादितं भवति। सम्पूर्णवेदे परमात्मनः एव अनुसन्धानम् उपपादनं। सः पूर्वकाण्डः वा भवेत् उत्तरकाण्डो वा भवेत्, पूर्वकाण्डे कर्मणः प्रतिपादनेन विस्ताररूपेण कर्मणः प्रतिपादनद्वारा कर्मणा अयं परमपुरुषः आराध्यः इति तदीयं स्वरूपं विस्तारितं भवति। उत्तरकाण्डे वेदान्ते वेदशिरोरूपे उपनिषत्सु शिरोरूपासु उपनिषत्सु परमपुरुषः ज्ञानवेद्यः ज्ञानकाण्डे ज्ञानस्वरूपरूपेण प्रतिपाद्यमानः ज्ञानेन अयम् आराध्यः इति तदीयं ज्ञानाराध्यत्वं प्रतिपाद्यते। अतः वेदेन पूर्णेनैव स एव प्रतिपाद्यः। सम्पूर्णः वेदः एव तत्प्रतिपाद्यत्वात् तत्स्वरूपरूपमेव। अतएव वेदः एव नारायणः वेदनारायणरूपेणैव उपपादनं। तत्प्रतिपाद्यत्वात् तत्स्वरूपं तत्। वेदः कस्य विस्तारः? प्रणवस्य विस्तारः। अकार उकार मकार संघुष्टं यत् ओंकाररूपेण उच्यमानं नादस्वरूपं च तत् तस्मादेव अयं वेदः समागतः। अतः तस्यैव विस्तारत्वात् प्रणवः वेदस्य एकः सूक्ष्मः रूपः गुट्का। प्रणवः इति चेत् वेदस्य एक गुट्का स्वरूपं सूक्ष्मस्वरूपं। वेदः भगवन्तं नारायणं परमपुरुषमेव उपपादयति चेत् प्रणवः अपि तमेव प्रतिपादयति। प्रणवः तमेव सूक्ष्मरूपेण प्रतिपादयति, तमेव विस्ताररूपेण वेदः प्रतिपादयति। अतः वेदप्रतिपाद्यत्वात् वेदस्वरूपः अयं नारायणः, प्रणवप्रतिपाद्यादपि प्रतिपाद्यत्वादपि प्रणवस्वरूपः एव अयं नारायणः परमात्मा परमपुरुषः। अतः तस्य प्रणवस्वरूपत्वं प्रणवशब्दवाच्यत्वं परमात्मनः कथम् इति अत्र निरूपयति। ओम इत्येतदक्षरमेव इदं सर्वं यद्वर्तते तत्सर्वम् ओम इत्याकारकम् अक्षरमेव। परमपुरुषः सृष्टेः आदौ अपि कथं प्रपञ्चसर्जनं कर्तव्यमिति चेत् वेदमेव आलोक्य, वेदः स्वयमेव स्वस्वरूपमेव खलु वेदम्। अतः वेदमेव आलोक्य वेदे यथा भणितं स्वेनैव तथैव सृष्टिमकरोत्, अन्यत् किमपि नास्ति। अतः वेदः परमपुरुषस्य कृते अपि सृष्टिस्थितिलयादिषु एकं मैन्युअल्, एक डैरी, एकं ग्रन्थविशेषः, एकं तत्त्वविशेषरूपेण विद्यमानं तदालोक्यैव सर्वं कर्तुं शक्यते। अत एव वदन्ति वेदः इत्याकारकः अस्माकं कृते विद्यमानः एकः मैन्युअल् रूपेण विद्यमानः, यदुक्तं तदेव अस्माभिः कर्तव्यं, तद्विरुद्धं नाचरणीयम्। तावता वयं मङ्गलमार्गं पश्यामः। तद्विरुद्ध आचरणादिकं भवति चेत् अमङ्गलं विद्याकारकम् आयात्येव। अतः भगवानेव वारं वारं स्पष्टं ब्रवीति यत् वेदोक्तमेव विहितमेव आचरन्तः भवन्तः तुष्टाः भूत्वा
अग्रे अग्रे मंगलमेव पश्यन्तः स्वकीयं श्रेयो मार्गं अवाप्नुवन्तु इति वारं वारं ब्रवीति। अन्यत् किमपि अस्मत्कृते अपेक्षितमेव न, वेद एव, वेदवाणीविलासः एव। वेदवाणीविलासे एव उपपादितं वेदस्य मूलस्वरूपं प्रणवः ओङ्कारः अकार उकार मकार संघुष्टः। यदिदं लोके इदानीं पश्यन्तः स्मः तत्सर्वमपि ओङ्कार एव। ओम् इत्येतदिदम् अक्षरम् इदं सर्वं तस्य उपव्याख्यानं भूतं भवद्भविष्यदिति। इदं सर्वमित्युक्तं चेत् केवलम् एतदेव न, एतस्मात् पूर्वं यदासीत् तदपि सोऽपि ओङ्कारः, अग्रे यद् भविष्यति सोऽपि ओङ्कारः। नाम पूर्वतनोऽपि ओङ्कारात् प्रणवात् परमपुरुषात् एव सृष्टः। भविष्ये यद्यद् भविष्यति तत्सर्वमपि प्रणवात् ओङ्कारात् तादृशात् तद्वाच्यात् परमपुरुषात् एव सृज्यमानः भविष्यति। भूतं भवत् भविष्यत् सर्वमोङ्कारः, एतदेव तस्य उपव्याख्यानं। सर्वमोङ्कारः इत्यस्य किं कोऽयमर्थः इति चेत् तस्य अयमर्थः केवलम् एतदेव इदानीं परिदृश्यमानं वर्तमानकालिकमेव न, भूतकालिकमपि भविष्यत्कालिकमपि निखिलमपि ओङ्कार एव। तावत् किं भोः, यच्चान्यत् त्रिकालातीतं त्रिकालमतीत्य यत् नित्यरूपेण वर्तते, भूतसूक्ष्मरूपेण प्रकृतिः वर्तते, अयं जीवः अपि नित्यरूपेण अस्ति। सः उत्पद्यमानः अपि न, पूर्वमुत्पन्नोऽपि न, अग्रे भविष्यति इत्यपि न। भगवानेव ईश्वरः वदति, यथा भवान् नित्यः, यथा अहं नित्यः तथा भवान् अपि नित्यः, है ना। मैं भी था, आप भी थे, मैं भी रहने वाला हूँ, आप भी रहने वाले हो, है ना। कालमतीत्य यद् वर्तते, कालसम्बन्धः एव नास्ति तत्कृते, तदपि ओङ्कार एव, तस्यैव तदपि ओङ्कार एव। अतः जीवोऽपि परमपुरुषस्यैव शरीरं। प्रकृतिः कार्यरूपेण विद्यमानमपि परमपुरुषस्य शरीरं, किमर्थमिति चेत् कारणमपि परमपुरुषस्य शरीरम्। अतः परमात्मा स्वशरीररूपेणैव इमं जीवं सूक्ष्मरूपेण स्वस्मिन्नेव अवस्थापयति। एवमेव एतत् प्रकृतिमपि सूक्ष्मरूपेण स्वस्मिन्नेव स्थापयति। यदा सृष्टिकालः तदानीं स्वशरीरमेव विस्तारयति, तदानीम् एतादृशः प्रपञ्चः भवति। एवं रूपेण वयं जीवाः अपि भिन्नभिन्नरूपेण भवामः, मनुष्यरूपेण, जीवजन्तुरूपेण, तिर्यक्जन्तुरूपेण, गजादिरूपेण, ब्याक्टीरियादिरूपेण, आस्माकीन कर्मानुगुणं वयं तत्तत् स्वरूपं प्राप्य कर्मभोगं कुर्मः। अतः यच्च अन्यत् त्रिकालमतीत्य वर्तते तदपि सर्वम् ओङ्कार एव। सर्वं परमात्मैव, परं ब्रह्मैव। यतोहि परमात्मा ओङ्कारवाच्यः, ओङ्कारः तस्य वाचकः। नाम सर्वम् ओङ्कार एव इति चेत् सर्वं परं ब्रह्मैव, सर्वं परमपुरुषस्य शरीरमेव, तद्भिन्नम् अन्यत् किमपि नास्ति एव। तदत्र अस्माभिः सभाष्यम् अध्येतव्यं। तत्र तु अस्मत्कृते पाठ्यरूपेण विद्यमानं भाष्यं तु सुबोधिनी भाष्यं। यच्च सुबोधिनी भाष्यं
आचार्यैः गोपालानन्दस्वामिभिः अनुगृहीतम्। ये च गोपालानन्दस्वामिनः श्री स्वामिनारायणस्य काले एव तैः सहैव उषित्वा तेषां स्वरूपादिकमपि सम्यक् अवगत्य तदादेशेनैव भाष्यरचनाञ्च अकुर्वन् तत्तादृशमिदं भाष्यं तस्य आदौ मङ्गलमाचरन्तः मङ्गलश्लोकम् अनुगृह्णन्ति। जाग्रत्स्वप्नसुषुप्तिवीचिनिचयक्षोभस्य योनास्पदम् यस्मिन्नस्तमुपैत्ययं सुरनरप्रायः प्रपञ्चोऽखिलः। वीचिनिचयक्षोभस्य योनास्पदम् यस्मिन्नस्तमुपैत्ययं सुरनरप्रायः प्रपञ्चोऽखिलः। जाग्रत्स्वप्नसुषुप्तिवीचिनिचयक्षोभस्य योनास्पदम् यस्मिन्नस्तमुपैत्ययं सुरनरप्रायः प्रपञ्चोऽखिलः। यस्मिन्नव्यवहार्यता यदुदये भेदो न सन्दृश्यते सोऽयं ज्ञानघनश्चकास्ति विमलः कैवल्यतेजोमयः। यस्मिन्नव्यवहार्यता यदुदये भेदो न सन्दृश्यते सोऽयं ज्ञानघनश्चकास्ति विमलः कैवल्यतेजोमयः। यस्मिन्नव्यवहार्यता यदुदये भेदो न सन्दृश्यते सोऽयं ज्ञानघनश्चकास्ति विमलः कैवल्यतेजोमयः। यश्चैतन्यघनः स एव तु गुणैरावेष्टितः संविशन् नानारूपविभेदवेषरचनास्तद्वासनामोहिताः। यश्चैतन्यघनः स एव गुणैरावेष्टितः संविशन् संविशन् नानारूपविभेदवेषरचनास्तद्वासनामोहिताः। बाह्यं स्वाप्नमनर्थमप्यनुभवन् लीनः सुषुप्तौ क्वचित् कालेनात्मनि तात्विकीं कलयते कश्चित् तुरीयां स्थितिम्। यनुभवन् लीनः सुषुप्तौ क्वचित् कालेनात्मनि तात्विकीं कलयते कश्चित् तुरीयां स्थितिम्। बाह्यं स्वाप्नमनर्थमप्यनुभवन् लीनः सुषुप्तौ क्वचित् कालेनात्मनि तात्विकीं कश्चित् तुरीयां स्थितिम्।